ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्दोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र चुरादिप्रकरणं पठन्तः स्मः। तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। अस्मिन् दशमे पाठे तत्र वयं खुडिखण्डने इति धातोः रूपाणि आदौ पठितवन्तः। विगतपाठे एव अस्य धातोः आरम्भः जातः आसीत्। तदनन्तरं वटिविभाजने इति धातुं पठितवन्तः। अत्र पाठभेदेन वडि इत्यपि धातुः भवति। ततः मडिभूषायां हर्षे च, ततः भडिकल्याणे, छर्दवमने, पुस्तबुस्त आदरानादरयोः, च्युदसञ्चोदने, नक्कधक्कनाशने एते धातवः पठिताः। तदनन्तरं चक्कव्यथने इति अस्य धातोः लट्लकारस्य रूपाणि वयम् उक्तवन्तः। गतपाठस्य अन्ते व्याख्यायाः या कापि पङ्क्तिः अस्माभिः नैव पठिता। अतः चक्कव्यथने इति धातोः आरभ्य एव अग्रे अस्माभिः रूपाणि वक्तव्यानि सन्ति। एतावान् विषयः गते पाठे प्रवृत्तः। अयं दशमः पाठः आसीत् चुरादिप्रकरणस्य। अधुना चुरादिप्रकरणस्यास्य अस्माकं क्रमे एकादशः पाठः तत्र आरब्धो भवति। एकादशे अस्मिन् पाठे चक्कधातोः लिट आरभ्य रूपाणि अधुना वक्तव्यानि सन्ति। तत्र परस्मैपदपक्षे चक्कयाञ्चकार, चक्कयाञ्चक्रतुः, चक्कयाञ्चक्रुः, चक्कयाञ्चकर्थचक्र, चक्कयाञ्चक्रथुः, चक्कयाञ्चकर, चक्र, चक्कयाञ्चक्र इति मध्यमपुरुषः उत्तमपुरुषे, चक्कयाञ्चक्रे, चक्रुवहे, चक्कयाञ्चक्रुमहे, क्षन्तव्य चक्कयाञ्चकार, चक्कयाञ्चकर, चक्कयाञ्चक्रुव, चक्कयाञ्चक्रुम इति परस्मैपदपक्षे रूपाणि भवन्ति। भुवः अनुप्रयोगे चक्कयां बभूव, चक्कयां बभूवतुः, चक्कयां बभूवुः, चक्कयां बभूविथ, चक्कयां बभूवथुः, चक्कयां बभूव, चक्कयां बभूव, चक्कयां बभूविव, चक्कयां बभूविम। असः अनुप्रयोगे चक्कयामास, चक्कयामासतुः, चक्कयामासुः, चक्कयामासिथ, चक्कयामासथुः, चक्कयामास, चक्कयामास, चक्कयामासिव, चक्कयामासिम। आत्मनेपदपक्षे चक्कयाञ्चक्रे, चक्कयाञ्चक्राते, चक्कयाञ्चक्रिरे, चक्कयाञ्चकृषे, चक्कयाञ्चक्राथे, चक्कयाञ्चकृढ्वे, चक्कयाञ्चक्रे, चक्कयाञ्चकृवहे, चक्कयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे चक्कयिता, चक्कयितारौ, चक्कयितारः, चक्कयितासि, चक्कयितास्थः, चक्कयितास्थ, चक्कयितास्मि, चक्कयितास्वः, चक्कयितास्मः। आत्मनेपदपक्षे चक्कयिता, चक्कयितारौ, चक्कयितारः, चक्कयितास्थः नैव चक्कयितासे, चक्कयितासाथे, चक्कयिताध्वे, चक्कयिताहे, चक्कयितास्वहे, चक्कयितास्महे। लृटि परस्मैपदपक्षे चक्कयिष्यति, चक्कयिष्यतः, चक्कयिष्यन्ति, चक्कयिष्यसि, चक्कयिष्यथः, चक्कयिष्यथ, चक्कयिष्यामि, चक्कयिष्यावः, चक्कयिष्यामः। आत्मनेपदपक्षे चक्कयिष्यते, चक्कयिष्येते, चक्कयिष्यन्ते, चक्कयिष्यसे, चक्कयिष्येथे, चक्कयिष्यध्वे, चक्कयिष्ये, चक्कयिष्यावहे, चक्कयिष्यामहे। लोटि परस्मैपदपक्षे चक्कयतु, चक्कयतु, चक्कयतात्, चक्कयतां, चक्कयन्तु, चक्कय, चक्कयतात्, चक्कयतं, चक्कयत, चक्कयानि, चक्कयाव, चक्कयाम। आत्मनेपदपक्षे
चक्कयतां चक्कयेतां चक्कयन्तां चक्कयस्व चक्कयेधां चक्कयध्वं चक्कयै चक्कयावहै चक्कयामहै। लङि परस्मैपदपक्षे अचक्कयत् अचक्कयताम् अचक्कयन् अचक्कयः अचक्कयतम् अचक्कयत अचक्कयम् अचक्कयाव अचक्कयाम। आत्मनेपदपक्षे अचक्कयत अचक्कयेताम् अचक्कयन्त अचक्कयथाः अचक्कयेथाम् अचक्कयध्वम् अचक्कये अचक्कयावहि अचक्कयामहि। विधिलिङ्गि परस्मैपदपक्षे चक्कयेत् चक्कयेतां चक्कयेयुः चक्कयेः चक्कयेतं चक्कयेत चक्कयेयं चक्कयेव चक्कयेम। आत्मनेपदपक्षे चक्कयेत चक्कयेयातां चक्कयेरन् चक्कयेथाः चक्कयेयाथां चक्कयेध्वं चक्कयेय चक्कयेवहि चक्कयेमहि। आशीलिङ्गि परस्मैपदपक्षे चक्यात् चक्यास्तां चक्यासुः चक्याः चक्यास्तं चक्यास्त चक्यासं चक्यास्व चक्यास्म। आत्मनेपदपक्षे चक्कयिषीष्ट चक्कयिषीयास्तां चक्कयिषीरन् चक्कयिषीष्ठाः चक्कयिषीयास्थां चक्कयिषीढ्वं चक्कयिषीय चक्कयिषीवहि चक्कयिषीमहि। लुङि परस्मैपदपक्षे अचचक्कत् अचचक्कताम् अचचक्कन् अचचक्कः अचचक्कतम् अचचक्कत अचचक्कम् अचचक्काव अचचक्काम। आत्मनेपदपक्षे अचचक्कत अचचक्केताम् अचचक्कन्त अचचक्कथाः अचचक्केथाम् अचचक्कध्वम् अचचक्के अचचक्कावहि अचचक्कामहि। लृटि परस्मैपदपक्षे नैव लृङि अचक्कयिष्यत् अचक्कयिष्यताम् अचक्कयिष्यन् अचक्कयिष्यः अचक्कयिष्यतम् अचक्कयिष्यत अचक्कयिष्यम् अचक्कयिष्याव अचक्कयिष्याम। आत्मनेपदपक्षे अचक्कयिष्यत अचक्कयिष्येताम् अचक्कयिष्यन्त अचक्कयिष्यथाः अचक्कयिष्येथाम् अचक्कयिष्यध्वम् अचक्कयिष्ये अचक्कयिष्यावहि अचक्कयिष्यामहि। ततः अग्रिमः धातुः अधुना द्रष्टव्यः। सः भवति चुक्क। अयमपि व्यथनार्थक एव, अतः अस्य रूपाणि वदामः। लटि परस्मैपदपक्षे चुक्कयति चुक्कयतः चुक्कयन्ति चुक्कयसि चुक्कयत्थः चुक्कयथ चुक्कयामि चुक्कयावः चुक्कयामः। आत्मनेपदपक्षे चुक्कयते चुक्कयेते चुक्कयन्ते चुक्कयसे चुक्कयेथे चुक्कयध्वे चुक्कये चुक्कयावहे चुक्कयामहे। लिटि परस्मैपदपक्षे चुक्कयाञ्चकार चुक्कयाञ्चक्रतुः चुक्कयाञ्चक्रुः चुक्कयाञ्चकर्थ चुक्कयाञ्चक्रतुः चक्र चुक्कयाञ्चकार चुक्कयाञ्चकर चुक्कयाञ्चकृव चुक्कयाञ्चकृम। भुवः अनुप्रयोग चुक्कयां बभूव चुक्कयां बभूवतुः चुक्कयां बभूवुः चुक्कयां बभूविथ चुक्कयां बभूवथुः चुक्कयां बभूव चुक्कयां बभूव चुक्कयां बभूविव चुक्कयां बभूविम। असः अनुप्रयोगे चुक्कयामास चुक्कयामासतुः चुक्कयामासुः चुक्कयामासिथ चुक्कयामासथुः चुक्कयामास चुक्कयामास चुक्कयामासिव चुक्कयामासिम। आत्मनेपदपक्षे चुक्कयाञ्चक्रे चुक्कयाञ्चक्राते चुक्कयाञ्चक्रिरे चुक्कयाञ्चकृषे चुक्कयाञ्चक्राथे चुक्कयाञ्चकृढ्ढे चुक्कयाञ्चक्रे चुक्कयाञ्चकृवहे चुक्कयाञ्चकृमहे। लुटि परस्मैपदपक्षे चुक्कयिता चुक्कयितारौ चुक्कयितारः चुक्कयितासे नैव चुक्कयितासि चुक्कयितास्थः चुक्कयितास्थ चुक्कयितास्मि चुक्कयितास्वः चुक्कयितास्मः। आत्मनेपदपक्षे चुक्कयिता चुक्कयितारौ चुक्कयितारः चुक्कयितासे चुक्कयितासाथे चुक्कयिताध्वे चुक्कयिताहे चुक्कयितास्वहे चुक्कयितास्महे। लृटि परस्मैपदपक्षे चुक्कयिष्यति चुक्कयिष्यतः चुक्कयिष्यन्ति चुक्कयिष्यसि चुक्कयिष्यथः चुक्कयिष्यथ चुक्कयिष्यामि चुक्कयिष्यावः चुक्कयिष्यामः। आत्मनेपदपक्षे चुक्कयिष्यते चुक्कयिष्येते चुक्कयिष्यन्ते चुक्कयिष्यसे चुक्कयिष्येथे चुक्कयिष्यध्वे चुक्कयिष्ये चुक्कयिष्यावहे चुक्कयिष्यामहे। ततः लोटि परस्मैपदपक्षे चुक्कयतु चुक्कयतात् चुक्कयतां चुक्कयन्तु चुक्कय चुक्कयतात् चुक्कयतं चुक्कयत चुक्कयानि चुक्कयाव चुक्कयाम। आत्मनेपदपक्षे चुक्कयतां चुक्कयेतां चुक्कयन्तां चुक्कयस्व चुक्कयेथां चुक्कयध्वं चुक्कयै चुक्कयावहै चुक्कयामहि। लङि परस्मैपदपक्षे अचुक्कयत् अचुक्कयताम् अचुक्कयन् अचुक्कयः अचुक्कयतम् अचुक्कयत अचुक्कयम् अचुक्कयाव अचुक्कयाम।
आत्मनेपदपक्षे अचुक्कयत अचुक्कयेताम् अचुक्कयन्त अचुक्कयथाः अचुक्कयेथाम् अचुक्कयध्वम् अचुक्कये अचुक्कयावहि अचुक्कयामहि। विधिलिङ्गिपरस्मैपदपक्षे चुक्कयेत् चुक्कयेतां चुक्कयेयुः चुक्कयेः चुक्कयेतं चुक्कयेत चुक्कयेयं चुक्कयेव चुक्कयेम। आत्मनेपदपक्षे चुक्कयेत चुक्कयेयातां चुक्कयेरन् चुक्कयेथाः चुक्कयेयाथां चुक्कयेध्वं चुक्कयेय चुक्कयेवहि चुक्कयेमहि। ततः आशीर्लिङ्गिपरस्मैपदपक्षे चुक्यात् चुक्यास्तां चुक्यासुः चुक्याः चुक्यास्तं चुक्यास्त चुक्यासं चुक्यास्व चुक्यास्म। आत्मनेपदपक्षे चुक्कैषीष्ट चुक्कैषीयास्तां चुक्कैषीरन् चुक्कैषीष्ठाः चुक्कैषीयास्थां चुक्कैषीढ्वं चुक्कैषीय चुक्कैषीवहि चुक्कैषीमहि। ततः आत्मनेपदपक्षे लुङि अचुचुक्कत् अचुचुक्कताम् अचुचुक्कन् अचुचुक्कः अचुचुक्कतम् अचुचुक्कत अचुचुक्कम् अचुचुक्काव अचुचुक्काम। आत्मनेपदपक्षे परस्मैपदपक्षे उक्तानि अधुना आत्मनेपदपक्षे अचुचुक्कत अचुचुक्केताम् अचुचुक्कन्त अचुचुक्कथाः अचुचुक्केथाम् अचुचुक्कध्वम् अचुचुक्के अचुचुक्कावहि अचुचुक्कामहि। लृङि परस्मैपदपक्षे अचुक्कयिष्यत् अचुक्कयिष्यताम् अचुक्कयिष्यन् अचुक्कयिष्यः अचुक्कयिष्यतम् अचुक्कयिष्यत अचुक्कयिष्यम् अचुक्कयिष्याव अचुक्कयिष्याम। आत्मनेपदपक्षे अचुक्कयिष्यत अचुक्कयिष्येताम् अचुक्कयिष्यन्त अचुक्कयिष्यथाः अचुक्कयिष्येथाम् अचुक्कयिष्यध्वम् अचुक्कयिष्ये अचुक्कयिष्यावहि अचुक्कयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः अस्ति क्षलशौचकर्मणि। शौचकर्मार्थे अयं धातुः भवति, सकर्मकः एव वर्तते। तत्र णिचि तदेव णिचि एव रूपाणि, परन्तु तत्र लटि परस्मैपदपक्षे क्षालयति क्षालयतः क्षालयन्ति क्षालयसि क्षालयथः क्षालयथ क्षालयामि क्षालयावः क्षालयामः। आत्मनेपदपक्षे क्षालयते क्षालयेते क्षालयन्ते क्षालयसे क्षालयेथे क्षालयध्वे क्षालये क्षालयावहे क्षालयामहे। लिटि परस्मैपदपक्षे क्षालयाञ्चकार क्षालयाञ्चक्रतुः क्षालयाञ्चक्रुः क्षालयान् चकर्थ क्षालयाञ्चकृथुः क्षालयान् चक्र क्षालयाञ्चकार क्षालयाञ्चकर क्षालयाञ्चक्रुव क्षालयाञ्चक्रुम। ततः भुवः अनुप्रयोगे क्षालयां बभूव क्षालयां बभूवतुः क्षालयां बभूवुः क्षालयां बभूविथ क्षालयां बभूवथुः क्षालयां बभूव क्षालयां बभूव क्षालयां बभूविव क्षालयां बभूविम। असः अनुप्रयोगे क्षालयामास क्षालयामासतुः क्षालयामासुः क्षालयामासिथ क्षालयामासथुः क्षालयामास क्षालयामास क्षालयामासिव क्षालयामासिम। आत्मनेपदपक्षे क्षालयाञ्चक्रे क्षालयाञ्चक्राते क्षालयाञ्चक्रिरे क्षालयाञ्चक्रुषे क्षालयाञ्चक्राथे क्षालयाञ्चक्रुड्भे क्षालयाञ्चक्रे क्षालयाञ्चक्रुवहे क्षालयाञ्चक्रुमहे। ततः लुटि परस्मैपदपक्षे क्षालयिता क्षालयितारौ क्षालयितारः क्षालयितासे क्षालयितासि क्षालयितास्थः क्षालयितास्थ क्षालयितास्मि क्षालयितास्वः क्षालयितास्मः। आत्मनेपदपक्षे क्षालयिता क्षालयितारौ क्षालयितारः क्षालयितासे क्षालयितासाथे क्षालयिताध्वे क्षालयिताहे क्षालयितास्वहे क्षालयितास्महे। लृटि परस्मैपदपक्षे क्षालयिष्यति क्षालयिष्यतः क्षालयिष्यन्ति क्षालयिष्यसि क्षालयिष्यथः क्षालयिष्यथ क्षालयिष्यामि क्षालयिष्यावः क्षालयिष्यामः। आत्मनेपदपक्षे क्षालयिष्यते क्षालयिष्येते क्षालयिष्यन्ते क्षालयिष्यसे क्षालयिष्येथे क्षालयिष्यध्वे क्षालयिष्ये क्षालयिष्यावहे क्षालयिष्यामहे। लोटि परस्मैपदपक्षे क्षालयतु क्षालयतात् क्षालयतां क्षालयन्तु क्षालय क्षालयतात् क्षालयतं क्षालयत क्षालयानि क्षालयाव क्षालयाम। आत्मनेपदपक्षे क्षालयतां क्षालयेतां क्षालयन्तां
क्षालयस्व क्षालयेथां क्षालयध्वं क्षालयै क्षालयावहै क्षालयामहै। लङि परस्मैपदपक्षे अक्षालयत् अक्षालयताम् अक्षालयन् अक्षालयः अक्षालयतम् अक्षालयत अक्षालयम् अक्षालयाव अक्षालयाम। आत्मनेपदपक्षे अक्षालयत अक्षालयेताम् अक्षालयन्त अक्षालयथाः अक्षालयेथाम् अक्षालयध्वम् अक्षालये अक्षालयावहि अक्षालयामहि। विधिलिङि परस्मैपदपक्षे क्षालयेत् क्षालयेतां क्षालयेयुः क्षालयेः क्षालयेतं क्षालयेत क्षालयेयं क्षालयेव क्षालयेम। आत्मनेपदपक्षे क्षालयेत क्षालयेयातां क्षालयेरन् क्षालयेथाः क्षालयेयाथां क्षालयेध्वं क्षालयेय क्षालयेवहि क्षालयेमहि। आशीलिङि परस्मैपदपक्षे क्षाल्यात् क्षाल्यास्तां क्षाल्यासुः क्षाल्याः क्षाल्यास्तं क्षाल्यास्ता क्षाल्यासं क्षाल्यास्व क्षाल्यास्म। आत्मनेपदपक्षे क्षालयिषीष्ट क्षालयिषीयास्तां क्षालयिषीरन् क्षालयिषीष्ठाः क्षालयिषीयास्तां क्षालयिषीढ्वं क्षालयिषीय क्षालयिषीवहि क्षालयिषीमहि। लुङि परस्मैपदपक्षे अत्र अभ्यासादिकार्यं भविष्यति, इत्वादिकमपि भविष्यति। अतः अचिक्षलत् अचिक्षलताम् अचिक्षलन् अचिक्षलः अचिक्षलतम् अचिक्षलत अचिक्षलम् अचिक्षलाव अचिक्षलाम। आत्मनेपदपक्षे अचिक्षलत अचिक्षलेताम् अचिक्षलन्त अचिक्षलथाः अचिक्षलेथाम् अचिक्षलध्वम् अचिक्षले अचिक्षलावहि अचिक्षलामहि इति इमानि अत्र रूपाणि ज्ञातव्यानि। अचिक्षले अचिक्षलावहि अचिक्षलामि। अस्तु। लृङि परस्मैपदपक्षे अक्षालयिष्यत् अक्षालयिष्यताम् अक्षालयिष्यन् अक्षालयिष्यः अक्षालयिष्यतम् अक्षालयिष्यत अक्षालयिष्यम् अक्षालयिष्याव अक्षालयिष्याम। आत्मनेपदपक्षे अक्षालयिष्यत अक्षालयिष्येताम् अक्षालयिष्यन्त अक्षालयिष्यथाः अक्षालयिष्येथाम् अक्षालयिष्यध्वम् अक्षालयिष्ये अक्षालयिष्यावहि अक्षालयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः वर्तते तलप्रतिष्ठायां प्रतिष्ठार्थकः अयं धातुः। लटि परस्मैपदपक्षे तालयति तालयतः तालयन्ति तालयसि तालयथः तालयथ तालयामि तालयावः तालयामः। आत्मनेपदपक्षे तालयते तालयेते तालयन्ते तालयसे तालयेथे तालयध्वे तालये तालयावहे तालयामहे। लृटि परस्मैपदपक्षे तालयाञ्चकार तालयाञ्चक्रतुः तालयाञ्चक्रुः तालयान् चकर्थ तालयान् चक्रतुः तालयान् चक्र तालयान् चक्र उत्तमपुरुषे तालयान् चकार तालयान् चकर तालयान् चक्रुव तालयान् चक्रुम। भुवः अनुप्रयोगे तालयां बभूव तालयां बभूवतुः तालयां बभूवुः तालयां बभूविथ तालयां बभूवथुः तालयां बभूव तालयां बभूव तालयां बभूविव तालयां बभूविम। असः अनुप्रयोगे तालयामास तालयामासतुः तालयामासुः तालयामासिथ तालयामासतुः तालयामास तालयामास तालयामासिव तालयामासिम। ततः लुटि परस्मैपदपक्षे तालयिता तालयितारौ तालयितारः तालयितासि तालयितास्थः तालयितास्थ तालयितास्मि तालयितास्वः तालयितास्मः। आत्मनेपदपक्षे तालयिता तालयितारौ तालयितारः तालयितासे तालयितासाथे तालयिताध्वे तालयिताहे तालयितास्वहे तालयितास्महे। लृटि परस्मैपदपक्षे तालयिष्यति तालयिष्यतः तालयिष्यन्ति तालयिष्यसि तालयिष्यथः तालयिष्यथ तालयिष्यामि तालयिष्यावः तालयिष्यामः। आत्मनेपदपक्षे तालयिष्यते तालयिष्येते तालयिष्यन्ते तालयिष्यसे तालयिष्येथे तालयिष्यध्वे तालयिष्ये तालयिष्यावहे तालयिष्यामहे। लोटि परस्मैपदपक्षे तालयतु तालयतात् तालयतां तालयन्तु तालय तालयतात् तालयतं तालयत तालयानि तालयाव तालयाम। आत्मनेपदपक्षे तालयतां तालयेतां तालयन्तां
तालयस्व तालयेथां तालयध्वं तालयै तालयावहै तालयामहै। लङि परस्मैपदपक्षे अतालयत् अतालयताम् अतालयन् अतालयः अतालयतम् अतालयत अतालयन् अतालयाव अतालयाम। आत्मनेपदपक्षे अतालयत अतालयेताम् अतालयन्त अतालयथाः अतालयेथाम् अतालयध्वम् अतालये अतालयावहि अतालयामहि। विधिलिङि परस्मैपदपक्षे तालयेत् तालयेतां तालयेयुः तालयेः तालयेतं तालयेत तालयेयं तालयेव तालयेम। आत्मनेपदपक्षे तालयेत तालयेयातां तालयेरन् तालयेथाः तालयेयाथां तालयेध्वं तालयेय तालयेवहि तालयेमहि। आश्रीलिङि परस्मैपदपक्षे ताल्यात् ताल्यास्तां ताल्यासुः ताल्याः ताल्यास्तं ताल्यास्त ताल्यासं ताल्यास्व ताल्यास्म। आत्मनेपदपक्षे तालयिषीष्ट तालयिषीयास्तां तालयिषीरन् तालयिषीष्ठाः तालयिषीयास्थां तालयिषीढ्वं तालयिषीय तालयिषीवहि तालयिषीमहि। लुङि परस्मैपदपक्षे अतीतलत् अतीतलताम् अतीतलन् अतीतलः अतीतलतम् अतीतलत अतीतलम् अतीतलाव अतीतलाम। आत्मनेपदपक्षे अतीतलत अतीतलेताम् अतीतलन्त अतीतलथाः अतीतलेथाम् अतीतलध्वम् अतीतले अतीतलावहि अतीतलामहि। लृङि परस्मैपदपक्षे अतालयिष्यत् अतालयिष्यताम् अतालयिष्यन् अतालयिष्यः अतालयिष्यतम् अतालयिष्यत अतालयिष्यम् अतालयिष्याव अतालयिष्याम। आत्मनेपदपक्षे अतालयिष्यत अतालयिष्येताम् अतालयिष्यन्त अतालयिष्यथाः अतालयिष्येथाम् अतालयिष्यध्वम् अतालयिष्ये अतालयिष्यावहि अतालयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे धातुः भवति तुल उन्माने इति। अत्र केचन विचाराः अग्रेपि सन्ति, परन्तु आदौ अस्य रूपाणि कथयामः। लटः लुङः च एकं रूपं मूले प्रदत्तं वर्तते, तोलयति अतूतुलत् इति रूपाणि आदौ वदामः। ततः कश्चन विशेषः यः अत्र उच्यमानः वर्तते तं पश्चात् द्रक्ष्यामः। लोटि परस्मैपदपक्षे क्षन्तव्यः लटि परस्मैपदपक्षे तोलयति तोलयतः तोलयन्ति तोलयसि तोलयथः तोलयथ तोलयामि तोलयावः तोलयामः। आत्मनेपदपक्षे तोलयते तोलयेते तोलयन्ते तोलयसे तोलयेथे तोलयद्धे तोलये तोलयावहे तोलयामहे। ततः लिटि परस्मैपदपक्षे तोलयाञ्चकार तोलयाञ्चक्रतुः तोलयाञ्चक्रुः तोलयाञ्चकर्थ तोलयाञ्चकृत्थुः तोलयाञ्चक्र तोलयाञ्चकार तोलयाञ्चकर तोलयाञ्चक्रुव तोलयाञ्चक्रुम। आत्मनेपदपक्षे नैव भुवः अनुप्रयोगे तोलयां बभूव तोलयां बभूवतुः तोलयां बभूवुः तोलयां बभूविथ तोलयां बभूव थुः तोलयां बभूव तोलयां बभूव तोलयां बभूविव तोलयां बभूविम। असः अनुप्रयोगे तोलयामास तोलयामास तुः तोलयामासुः तोलयामासिथ तोलयामासथुः तोलयामास तोलयामास तोलयामासिव तोलयामासिम। आत्मनेपदपक्षे तोलयाञ्चक्रे तोलयाञ्चक्राते तोलयाञ्चक्रिरे तोलयाञ्चकृषे तोलयाञ्चक्राथे तोलयाञ्चकृढ्वे तोलयाञ्चक्रे तोलयाञ्चकृवहे तोलयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे तोलयिता तोलयितारौ तोलयितारः तोलयितासि तोलयितास्थः तोलयितास्थ तोलयितास्मि तोलयितास्वः तोलयितास्मः। आत्मनेपदपक्षे तोलयिता तोलयितारौ तोलयितारः तोलयितासे तोलयितासाथे तोलयिताद्भे तोलयिताहे तोलयितास्वहे तोलयितास्महे। ततः लृटि परस्मैपदपक्षे तोलयिष्यति तोलयिष्यतः तोलयिष्यन्ति तोलयिष्यसि तोलयिष्यथः तोलयिष्यथ तोलयिष्यामि तोलयिष्यावः तोलयिष्यामः। आत्मनेपदपक्षे तोलयिष्यते तोलयिष्येते तोलयिष्यन्ते तोलयिष्यसे तोलयिष्येथे तोलयिष्यद्भे तोलयिष्ये तोलयिष्यावहे तोलयिष्यामहे। ततः लोटि परस्मैपदपक्षे
तोलयतु तोलयतात तोलयतां तोलयन्तु तोलय तोलयतात तोलयतं तोलयत तोलयानि तोलयाव तोलयामः आत्मनेपदपक्षे तोलयतां तोलयेतां तोलयन्तां तोलयस्व तोलयेथां तोलयध्वं तोलयै तोलयावहै तोलयामहै। ततः लङि परस्मैपदपक्षे अतोलयत् अतोलयेताम् अतोलयन् नैव अतोलयत् अतोलयताम् अतोलयन् अतोलयः अतोलयत् तम् अतोलयत अतोलयम् अतोलयाव अतोलयाम। ततः आत्मनेपदपक्षे अतोलयत अतोलयेताम् अतोलयन्त अतोलयथाः अतोलयेथाम् अतोलयध्वम् अतोलये अतोलयावहि अतोलयामहि। ततः विधिलिङि परस्मैपदपक्षे तोलयेत् तोलयेतां तोलयेयुः तोलयेः तोलयेतं तोलयेत तोलयेयं तोलयेव तोलयेम। आत्मनेपदपक्षे तोलयेत तोलयेयातां तोलयेरन् तोलयेथाः तोलयेयाथां तोलयेध्वं तोलयेय तोलयेवहि तोलयेमहि। ततः आशीर्लिङि तोल्यात् तोल्यास्तां तोल्यासुः तोल्याः तोल्यास्तं तोल्यास्त तोल्यासं तोल्यास्व तोल्यास्म। आत्मनेपदपक्षे तोलयिषीष्ट तोलयिषीयास्तां तोलयिषीरन् तोलयिषीष्ठाः तोलयिषीयास्थां तोलयिषीढ्वं तोलयिषीय तोलयिषीवहि तोलयिषीमहि। ततः लुङि परस्मैपदपक्षे अतूतुलत् अतूतुलत् अतूतुलेताम् नैव अतूतुलत् अतूतुलताम् अतूतुलन् अतूतुलः अतूतुलतम् अतूतुलत अतूतुलम् अतूतुलाव अतूतुलाम। आत्मनेपदपक्षे अतूतुलत अतूतुलेताम् अतूतुलन्त अतूतुलथाः अतूतुलेथाम् अतूतुलध्वम् अतूतुले अतूतुलावहि अतूतुलामहि। लृङि परस्मैपदपक्षे अतोलयिष्यत् अतोलयिष्यताम् अतोलयिष्यन् अतोलयिष्यः अतोलयिष्यतम् अतोलयिष्यत अतोलयिष्यम् अतोलयिष्याव अतोलयिष्याम। आत्मनेपदपक्षे अतोलयिष्यत अतोलयिष्येताम् अतोलयिष्यन्त अतोलयिष्यथाः अतोलयिष्येथाम् अतोलयिष्यध्वम् अतोलयिष्ये अतोलयिष्यावहि अतोलयिष्यामहि इति इमानि रूपाणि भवन्ति। व्याख्याता कथयति कथमिति मूले तत्र उक्तं कथं तुलयति तुलना इत्यादि तुलयति तुलना इत्यादयः प्रयोगाः कथं नाम अत्र णिचि परतः लघुपदगुणः भवेत् खलु तोलयति तोलना इति स्यात् खलु तदेव कथयति लघुपदगुणप्रसङ्गात् इति भावः नाम लघुपदगुणः स्यात् खलु तुलनेति कथयति ण्यासषन्थो युच् इति भावः ण्यासषन्थो युच् नाम युचि तत्र ण्यन्तात् युच् भवति ण्यन्तात् युच् चेत् तर्हि णिचि परतः लघुपदगुणः स्यात् खलु इति। अतः एते प्रयोगाः कथं वा सम्भवन्ति इति चेत् कथयति समाधत्ते अतुलोपमाभ्याम् इति मूले पश्यन्तु तुल्यार्थैरतुलोपमाभ्यां तृतीयान्यतरस्याम् इति सूत्रं खलु पठितमस्माभिः कारकेषु तत्र अतुलोपमाभ्यां कथयति इति निपातनात् आदन्तस्य तुलाशब्दस्य सिद्धौ ततः णिच् तुलाशब्दः आदौ निपात्यते तदनन्तरं णिच् प्रत्ययः क्रियते। व्याख्याता कथयति आदन्तस्य इति कथयति तुलधातोः ण्यन्तात् पचाद्यचि निपातनात् गुणाभावे स्त्रीत्वे तुलाशब्दः आदन्तः ततः तत्करोति तदा चष्टे तुलां करोति अथवा तुलाम् आचरति किमपि एवं इति णिचि इष्टवत्वात् टिलोपे तुलि इति ण्यन्ताल्लटस्तिपि युचि च तुलयति इति तुलनेति च रूपम् आकारलोपस्य अचः परस्मिन् पूर्वविधौ इति स्थानिवत्वान्न गुण इति भावः नाम प्रयोगस्य सिद्धिः प्रकारान्तरेण कृता ज्ञापकं तत्र स्वीकृतम् अतुलोपमाभ्याम् इत्यत्र कृतः तुला इति प्रयोगः तदवशात् तुलयति तुलना तुला इत्यादयः प्रयोगाः अपि साधिताः अर्थभेदः किञ्चित् भवति परन्तु प्रयोगस्तु सिद्ध्यति इत्यस्ति। अग्रे अग्रिमं धातुम् अधुना पश्यामः सः वर्तते दुल उत्क्षेपे उत्क्षेपार्थे अयं धातुः दुल इति वर्तते सकर्मकः
तत्र लटि परस्मैपदपक्षे दोलयति दोलयतः दोलयन्ति दोलयसि दोलयथः दोलयथ दोलयामि दोलयावः दोलयामः आत्मनेपदपक्षे दोलयते दोलयेते दोलयन्ते दोलयसे दोलयेथे दोलयध्वे दोलये दोलयावहे दोलयामहे। ततः लिटि परस्मैपदपक्षे दोलयाञ्चकार दोलयाञ्चक्रतुः दोलयाञ्चक्रुः दोलयाञ्चकर्थ दोलयाञ्चक्रतुः दोलयाञ्चक्र दोलयाञ्चकार दोलयाञ्चकर दोलयाञ्चक्रुव दोलयाञ्चक्रुम भुवः अनुप्रयोगे दोलयां बभूव दोलयां बभूवतुः दोलयां बभूवुः दोलयां बभूविथ दोलयां बभूवत्थुः दोलयां बभूव दोलयां बभूव दोलयां बभूविव दोलयां बभूविम। असः अनुप्रयोगे दोलयामास दोलयामासतुः दोलयामासुः दोलयामासिथ दोलयामासथुः दोलयामास दोलयामास दोलयामासिव दोलयामासिम। आत्मनेपदपक्षे दोलयाञ्चक्रे दोलयाञ्चक्राते दोलयाञ्चक्रिरे दोलयाञ्चक्रुषे दोलयाञ्चक्राथे दोलयाञ्चक्रुड्ढे दोलयाञ्चक्रे दोलयाञ्चक्रुवहे दोलयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे दोलयिता दोलयितारौ दोलयितारः दोलयितासि दोलयितास्थः दोलयितास्थ दोलयितास्मि दोलयितास्वः दोलयितास्मः। आत्मनेपदपक्षे दोलयिता दोलयितारौ दोलयितारः दोलयितासे दोलयितासाथे दोलयिताद्वे दोलयिताहे दोलयितास्वहे दोलयितास्महे। ततः लृटि परस्मैपदपक्षे दोलयिष्यति दोलयिष्यतः दोलयिष्यन्ति दोलयिष्यसि दोलयिष्यथः दोलयिष्यथ दोलयिष्यामि दोलयिष्यावः दोलयिष्यामः। आत्मनेपदपक्षे दोलयिष्यते दोलयिष्यते दोलयिष्यन्ते दोलयिष्यसे दोलयिष्यथे दोलयिष्यध्वे दोलयिष्ये दोलयिष्यावहे दोलयिष्यामहे। लोटि परस्मैपदपक्षे दोलयतु दोलयतात् दोलयतां दोलयन्तु दोलय दोलयतात् दोलयतं दोलयत दोलयानि दोलयाव दोलयाम। आत्मनेपदपक्षे दोलयतां दोलयेतां दोलयन्तां दोलयस्व दोलयेथां दोलयध्वं दोलयै दोलयावहै दोलयामहै। ततः लङि परस्मैपदपक्षे अदोलयत् अदोलयताम् अदोलयन् अदोलयः अदोलयतम् अदोलयत अदोलयम् अदोलयाव अदोलयाम। आत्मनेपदपक्षे अदोलयत अदोलयेताम् अदोलयन्त अदोलयथाः अदोलयेथाम् अदोलयध्वम् अदोलये अदोलयावहे अदोलयामहे। विधिलिङि परस्मैपदपक्षे दोलयेत् दोलयेतां दोलयेयुः दोलयेः दोलयेतं दोलयेत दोलयेयं दोलयेव दोलयेम। आत्मनेपदपक्षे दोलयेता दोलयेयातां दोलयेरन् दोलयेथाः दोलयेयाथां दोलयेध्वं दोलयेय दोलयेवहि दोलयेमहि। आशीर्लिङि परस्मैपदपक्षे दोल्यात् दोल्यास्तां दोल्यासुः दोल्याः दोल्यास्तं दोल्यास्त दोल्यासं दोल्यास्व दोल्यास्म। आत्मनेपदपक्षे दोलयिषीष्ट दोलयिषीयास्तां दोलयिषीरन् दोलयिषीष्ठाः दोलयिषीयास्थां दोलयिषीढ्वं दोलयिषीय दोलयिषीवहि दोलयिषीमहि। लुङि परस्मैपदपक्षे अदूदुलत् अदूदुलत् अदूदुलताम् अदूदुलन् अदूदुलः अदूदुलतम् अदूदुलत अदूदुलम् अदूदुलाव अदूदुलाम। आत्मनेपदपक्षे अदूदुलत अदूदुलेताम् अदूदुलन्त अदूदुलथाः अदूदुलेथाम् अदूदुलध्वम् अदूदुले अदूदुलावहि अदूदुलामहि। लृङि परस्मैपदपक्षे अदोलयिष्यत् अदोलयिष्यताम् अदोलयिष्यन् अदोलयिष्यः अदोलयिष्यतम् अदोलयिष्यत अदोलयिष्यम् अदोलयिष्याव अदोलयिष्याम। आत्मनेपदपक्षे अदोलयिष्यत अदोलयिष्येताम् अदोलयिष्यन्त अदोलयिष्यथाः अदोलयिष्येथाम् अदोलयिष्यध्वम् अदोलयिष्ये अदोलयिष्यावहि अदोलयिष्यामहि। सम्यक्। अग्रिमः धातुः भवति पुलमहत्त्वे महत्वार्थकः एषः धातुः भवति अकर्मकः। लटि परस्मैपदपक्षे पोलयति पोलयतः पोलयन्ति पोलयसि पोलयत्थः पोलयथ पोलयामि पोलयावः पोलयामः। आत्मनेपदपक्षे पोलयते पोलयेते पोलयन्ते पोलयसे पोलयेथे पोलयध्वे पोलये पोलयावहे पोलयामहे। लिटि परस्मैपदपक्षे पोलयाञ्चकार पोलयाञ्चक्रतुः पोलयाञ्चक्रुः पोलयाञ्चकर्थ पोलयाञ्चक्रतुः पोलयाञ्चक्र पोलयाञ्चकार पोलयाञ्चकर पोलयाञ्चक्रुव पोलयाञ्चक्रुम। भुवः अनुप्रयोगे पोलयां बभूव पोलयां बभूवतुः पोलयां बभूवुः पोलयां बभूविथ पोलयां बभूवथुः पोलयां बभूव
पोलयां बभूव पोलयां बभूविव पोलयां बभूविम असः अनुप्रयोगे पोलयामास पोलयामासतुः पोलयामासुः पोलयामासिथ पोलयामासतुः पोलयामास पोलयामास पोलयामासिव पोलयामासिम आत्मनेपदपक्षे पोलयाञ्चक्रे पोलयाञ्चक्राते पोलयाञ्चक्रिरे पोलयाञ्चकृषे पोलयाञ्चक्राथे पोलयाञ्चकृड्वे पोलयाञ्चक्रे पोलयाञ्चकृवहे पोलयाञ्चक्रिमहे लुटि परस्मैपदपक्षे पोलयिता पोलयितारो पोलयितारः पोलयितासि पोलयितास्थः पोलयितास्थ पोलयितास्मि पोलयितास्वः पोलयितास्मः आत्मनेपदपक्षे पोलयिता पोलयितारो पोलयितारः पोलयितासे पोलयितासाथे पोलयिताद्वे पोलयिताहे पोलयितास्वहे पोलयितास्महे ततः लृटि परस्मैपदपक्षे पोलयिष्यति पोलयिष्यतः पोलयिष्यन्ति पोलयिष्यसि पोलयिष्यथः पोलयिष्यथः पोलयिष्यामि पोलयिष्यावः पोलयिष्यामः आत्मनेपदपक्षे पोलयिष्यते पोलयिष्येते पोलयिष्यन्ते पोलयिष्यसे पोलयिष्येथे पोलयिष्यध्वे पोलयिष्ये पोलयिष्यावहे पोलयिष्यामहे लोटि परस्मैपदपक्षे पोलयतु पोलयतात् पोलयतां पोलयन्तु पोलय पोलयतात् पोलयतं पोलयत पोलयानि पोलयाव पोलयाम आत्मनेपदपक्षे पोलयतां पोलयेतां पोलयन्तां पोलयस्व पोलयेथां पोलयध्वं पोलयै पोलयावहै पोलयामहै लङि परस्मैपदपक्षे अपोलयत् अपोलयेताम् अपोलयताम् अपोलयन् अपोलयः अपोलयतम् अपोलयत अपोलयम् अपोलयाव अपोलयाम आत्मनेपदपक्षे अपोलयत अपोलयेताम् अपोलयन्त अपोलयथाः अपोलयेथाम् अपोलयध्वम् अपोलये अपोलयावहि अपोलयामहि विधिलिङि परस्मैपदपक्षे पोलयेत् पोलयेतां पोलयेयुः पोलयेः पोलयेतं पोलयेत पोलयेयं पोलयेव पोलयेम आत्मनेपदपक्षे पोलयेत पोलयेयातां पोलयेरन् पोलयेथाः पोलयेयाथां पोलयेध्वं पोलयेय पोलयेवहि पोलयेमहि आशीर्लिङि परस्मैपदपक्षे पोल्यात् पोल्यास्तां पोल्यासुः पोल्याः पोल्यास्तं पोल्यास्त पोल्यासं पोल्यास्व पोल्यास्म आत्मनेपदपक्षे पोलयिषीष्ट पोलयिषियास्तां पोलयिषीरन् पोलयिषीष्ठाः पोलयिषियास्थां पोलयिषीढ्वं पोलयिषीय पोलयिषीवहि पोलयिष्येमहि लुङि परस्मैपदपक्षे अपूपुलत् अपूपुलताम् अपूपुलन् अपूपुलः अपूपुलतम् अपूपुलत अपूपुलम् अपूपुलाव अपूपुलाम आत्मनेपदपक्षे अपूपुलता अपूपुलेताम् अपूपुलन्त अपूपुलथाः अपूपुलेथाम् अपूपुलध्वम् अपूपुले अपूपुलावहि अपूपुलामहि लृङि परस्मैपदपक्षे अपोलयिष्यत् अपोलयिष्येताम् अपोलयिष्यन् अपोलयिष्यत् अपोलयिष्यताम् अपोलयिष्यन् अपोलयिष्यः अपोलयिष्यतम् अपोलयिष्यत अपोलयिष्यम् अपोलयिष्याव अपोलयिष्याम आत्मनेपदपक्षे अपोलयिष्यत अपोलयिष्येताम् अपोलयिष्यन्त अपोलयिष्यथाः अपोलयिष्येथाम् अपोलयिष्यध्वम् अपोलयिष्ये अपोलयिष्यावहि अपोलयिष्यामहि आत्मनेपदपक्षे अपोलयिष्यत् नैव जातानि आत्मनेपदपक्षे अपि जातानि अग्रिमं धातुम् अधुना पठामः सः च भवति चुलसमुच्छ्राये समुच्छ्रायार्थे अयं धातुः भवति तत्र लटि परस्मैपदपक्षे चोलयति चोलयतः चोलयन्ति चोलयसि चोलयथः चोलयथ चोलयामि चोलयावः चोलयामः आत्मनेपदपक्षे चोलयते चोलयेते चोलयन्ते चोलयसे चोलयेथे चोलयध्वे चोलये चोलयावहे चोलयामहे लिटि परस्मैपदपक्षे चोलयाञ्चकार चोलयाञ्चक्रतुः चोलयाञ्चक्रुः चोलयाञ्चकर्थ चोलयाञ्चक्रतुः चक्र चोलयान् चकार चोलयान् चकर चोलयान् चकृव चोलयान् चकृम ततः भुवः अनुप्रयोगे चोलयां बभूव चोलयां बभूवतुः चोलयां बभूवुः चोलयां बभूविथ चोलयां बभूवथुः चोलयां बभूव चोलयां बभूव चोलयां बभूविव चोलयां बभूविम असः अनुप्रयोगे चोलयामास चोलयामासतुः चोलयामासुः चोलयामासिथ चोलयामासथुः चोलयामास चोलयामास चोलयामासिव चोलयामासिम आत्मनेपदपक्षे चोलयाञ्चक्रे चोलयाञ्चक्राते चोलयाञ्चक्रिरे चोलयाञ्चकृषे चोलयाञ्चक्राथे चोलयाञ्चकृड्वे चोलयाञ्चक्रे चोलयाञ्चकृवहे चोलयाञ्चकृमहे
लुटि परस्मै पदपक्षे चोलयिता चोलयितारौ चोलयितारः चोलयितासे चोलयिता साथे चोलयिताध्वे चोलयिता है चोलयिता स्वहे चोलयिता स्महे। आत्मनेपदपक्षे चोलयिता चोलयितारौ चोलयितारः चोलयितासे चोलयिता साथे चोलयिताध्वे चोलयिता है चोलयिता स्वहे चोलयिता स्महे। लृटि परस्मै पदपक्षे चोलयिष्यति चोलयिष्यतः चोलयिष्यन्ति चोलयिष्यसि चोलयिष्यथः चोलयिष्यथः चोलयिष्यामि चोलयिष्यावः चोलयिष्यामः। आत्मनेपदपक्षे चोलयिष्यते चोलयिष्येते चोलयिष्यन्ते चोलयिष्यसे चोलयिष्येथे चोलयिष्यध्वे चोलयिष्ये चोलयिष्यावहे चोलयिष्यामहे। लोटि परस्मै पदपक्षे चोलयतु चोलयतात् चोलयतां चोलयन्तु चोलय चोलयतात् चोलयतं चोलयत चोलयानि चोलयाव चोलयाम। आत्मनेपदपक्षे लुटि लुटि इमानि रूपाणि उच्यमानानि सन्ति। अस्तु आत्मनेपदपक्षे चोलयतां चोलयेतां चोलयन्तां चोलयस्व चोलयेथां चोलयध्वं चोलयै चोलयावहै चोलयामहै। लङि परस्मै पदपक्षे अचोलयत् अचोलयताम् अचोलयन् अचोलयः अचोलयतम् अचोलयत अचोलयम् अचोलयाव अचोलयाम। आत्मनेपदपक्षे अचोलयत अचोलयेताम् अचोलयन्त अचोलयथाः अचोलयेथाम् अचोलयध्वम् अचोलये अचोलयावहि अचोलयामहि। विधिनेय परस्मै पदपक्षे चोलयेत् चोलयेतां चोलयेयुः चोलयेः चोलयेतं चोलयेत चोलयेयं चोलयेव चोलयेम। आत्मनेपदपक्षे चोलयेत चोलयेयातां चोलयेरन् चोलयेथाः चोलयेयाथां चोलयेध्वं चोलयेय चोलयेवहि चोलयेमहि। आशीर्लिङ्गे परस्मै पदपक्षे चोल्यात् चोल्यास्तां चोल्यासुः चोल्याः चोल्यास्तं चोल्यास्त चोल्यासं चोल्यास्व चोल्यास्म। आत्मनेपदपक्षे चोलयिषीष्ट चोलयिषीयास्तां चोलयिषीरन् चोलयिषीष्ठाः चोलयिषीयास्थां चोलयिषीढ्वं चोलयिषीय चोलयिषीवहि चोलयिषीमहि। लुङि परस्मै पदपक्षे अचूचुलत् अचूचुलताम् अचूचुलन् अचूचुलः अचूचुलतम् अचूचुलत अचूचुलम् अचूचुलाव अचूचुलाम। आत्मनेपदपक्षे अचूचुलत अचूचुलेताम् अचूचुलन्त अचूचुलथाः अचूचुलेथाम् अचूचुलध्वम् अचूचुले अचूचुलावहि अचूचुलामहि। लृङि परस्मै पदपक्षे अचोलयिष्यत् अचोलयिष्यताम् अचोलयिष्यन् अचोलयिष्यः अचोलयिष्यतम् अचोलयिष्यत अचोलयिष्यम् अचोलयिष्याव अचोलयिष्याम। आत्मनेपदपक्षे अचोलयिष्यत अचोलयिष्येताम् अचोलयिष्यन्त अचोलयिष्यथाः अचोलयिष्येथाम् अचोलयिष्यध्वम् अचोलयिष्ये अचोलयिष्यावहि अचोलयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे धातुः वर्तते मूलरोहणे रोहणार्थकः अयं धातुः वर्तते। अण्यन्तः मूली इति धातुः अत्र भवति। अस्य परस्मैपदपक्षे लटि मूलयति मूलयतः मूलयन्ति मूलयसि मूलयथः मूलयथ मूलयामि मूलयावः मूलयामः। आत्मनेपदपक्षे मूलयते मूलयेते मूलयन्ते मूलयसे मूलयथे मूलयध्वे मूलये मूलयावहे मूलयामहे। लिटि परस्मैपदपक्षे मूलयान् चकार मूलयान् चक्रतुः मूलयान् चक्रुः मूलयान् चकर्थ मूलयान् चक्रथुः मूलयान् चक्रमूलयान् चकारमूलयान् चकरमूलयान् चक्रुवमूलयान् चक्रुम। भुवः अनुप्रयोगे मूलयां बभूव मूलयां बभूवतुः मूलयां बभूवुः मूलयां बभूविथ मूलयां बभूवथुः मूलयां बभूव मूलयां बभूव मूलयां बभूविव मूलयां बभूविम। असः अनुप्रयोगे मूलयामास मूलयामासतुः मूलयामासुः मूलयामासिथ मूलयामासथुः मूलयामास मूलयामास मूलयामासिव मूलयामासिम। लुटि परस्मैपदपक्षे मूलयिता मूलयितारौ मूलयितारः मूलयितासि मूलयितास्थः मूलयितास्थ मूलयितास्मि मूलयितास्वः मूलयितास्मः। आत्मनेपदपक्षे मूलयिता मूलयितारौ मूलयितारः मूलयितासे मूलयितासाथे मूलयिताध्वे मूलयिताहे मूलयितास्वहे मूलयितास्महे। लृटि परस्मैपदपक्षे मूलयिष्यति मूलयिष्यतः मूलयिष्यन्ति मूलयिष्यसि मूलयिष्यथः मूलयिष्यथ मूलयिष्यामि मूलयिष्यावः मूलयिष्यामः। आत्मनेपदपक्षे मूलयिष्यते मूलयिष्येते मूलयिष्यन्ते मूलयिष्यसे मूलयिष्यथे मूलयिष्यध्वे मूलयिष्ये मूलयिष्यावहे मूलयिष्यामहे। लोटि परस्मैपदपक्षे मूलयतु मूलयतात् मूलयतां मूलयन्तु मूलय मूलयतात् मूलयतं मूलयत मूलयानि मूलयाव मूलयाम। आत्मनेपदपक्षे मूलयतां मूलयेतां मूलयन्तां मूलयस्व मूलयेथां मूलयध्वं मूलयै मूलयावहै मूलयामहै। लङि परस्मैपदपक्षे अमूलयत् अमूलयताम् अमूलयन् अमूलयः अमूलयतम् अमूलयत अमूलयम् अमूलयाव अमूलयाम। आत्मनेपदपक्षे
अमूलयत अमूलयेताम् अमूलयन्त अमूलयथाः अमूलयेथाम् अमूलयध्वम् अमूलये अमूलयामहि अमूलयामहि। विधिलिंगी परस्मैपदपक्षे मूलयेत् मूलयेतां मूलयेयुः मूलयेः मूलयेतं मूलयेत मूलयेयं मूलयेव मूलयेम। आत्मनेपदपक्षे मूलयेत मूलयेयातां मूलयेरन् मूलयेथाः मूलयेयाथां मूलयेध्वं मूलयेय मूलयेवहि मूलयेमहि। लुङि परस्मैपदपक्षे मूल्यात् नैव आशीर्लिङ्गि परस्मैपदपक्षे मूल्यात् मूल्यास्तां मूल्यासुः मूल्याः मूल्यास्तं मूल्यास्त मूल्यासं मूल्यास्व मूल्यास्म। आत्मनेपदपक्षे मूलयिषीष्टमूलयिषीयास्तां मूलयिषीरन् मूलयिषीष्ठाः मूलयिषीयास्तां मूलयिषीढ्वं मूलयिषीय मूलयिषीवहि मूलयिषीमहि। लुङि परस्मैपदपक्षे अमूमुलत् अमूमुले अमूमुलताम् अमूमुलन्ता नैव अमूमुलन् मध्यमपुरुषे अमूमुलः अमूमुलतम् अमूमुलत अमूमुलम् अमूमुलाव अमूमुलाम। आत्मनेपदपक्षे अमूमुलत अमूमुलेताम् अमूमुलन्त अमूमुलथाः अमूमुलेथाम् अमूमुलध्वम् अमूमुले अमूमुलावहि अमूमुलामहि। लृङि परस्मैपदपक्षे अमूलयिष्यत् अमूलयिष्यताम् अमूलयिष्यन् अमूलयिष्यः अमूलयिष्यतम् अमूलयिष्यत अमूलयिष्यम् अमूलयिष्याव अमूलयिष्याम। आत्मनेपदपक्षे अमूलयिष्यत अमूलयिष्येताम् अमूलयिष्यन्त अमूलयिष्यथाः अमूलयिष्येथाम् अमूलयिष्यध्वम् अमूलयिष्ये अमूलयिष्यावहि अमूलयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे कलबिलक्षेपे बिल नास्ति विल विल वकारादिः एषः धातुः स्यात् यतोहि अग्रे बिल इत्यपि अस्ति खलु अतः अयं पाठः अत्र परिष्करणीयः। वि इति अस्ति कलविलक्षेपे क्षेपार्थकम् एतद्धातुद्वयं भवति। तत्र आम् कालधातोः रूपाणि आदौ वयं वदामः। लटि परस्मैपदपक्षे कालयति कालयतः कालयन्ति कालयसि कालयथः कालयथ कालयामि कालयावः कालयामः। आत्मनेपदपक्षे कालयते कालयेते कालयन्ते कालयसे कालयथे कालयध्वे कालये कालयावहे कालयामहे। ततः लिटि परस्मैपदपक्षे कालयाञ्चकार कालयाञ्चक्रतुः कालयाञ्चक्रुः कालयान् चकर्थकालयाञ्चकृत्थुः कालयाञ्चक्रकालयाञ्चकार कालयाञ्चक्रकालयाञ्चकृव कालयाञ्चकृम। भुवः अनुप्रयोगे कालयां बभूव कालयां बभूवतुः कालयां बभूवुः कालयां बभूविथ कालयां बभूवथुः कालयां बभूव कालयां बभूव कालयां बभूविव कालयां बभूविम। असः अनुप्रयोगे कालयामास कालयामासतुः कालयामासुः कालयामासिथ कालयामासथुः कालयामास कालयामास कालयामासिव कालयामासिम। आत्मनेपदपक्षे कालयाञ्चक्रे कालयाञ्चक्राते कालयाञ्चक्रिरे कालयाञ्चकृषे कालयाञ्चक्राथे कालयाञ्चकृढ्वे कालयाञ्चक्रे कालयाञ्चकृवहे कालयाञ्चकृमहे। लुटि परस्मैपदपक्षे कालयिता कालयितारौ कालयितारः कालयितासे कालयितासि कालयितास्थः कालयितास्थ कालयितास्मि कालयितास्वः कालयितास्मः। आत्मनेपदपक्षे कालयिता कालयितारौ कालयितारः कालयितासे कालयितासाथे कालयिताध्वे कालयिताहे कालयितास्वहे कालयितास्महे। लृटि परस्मैपदपक्षे कालयिष्यति कालयिष्यतः कालयिष्यन्ति कालयिष्यसि कालयिष्यथः कालयिष्यथ कालयिष्यामि कालयिष्यावः कालयिष्यामः। आत्मनेपदपक्षे कालयिष्यते कालयिष्येते कालयिष्यन्ते कालयिष्यसे कालयिष्येथे कालयिष्यध्वे कालयिष्ये कालयिष्यावहे कालयिष्यामहे। लोटि परस्मैपदपक्षे कालयतु कालयतात् कालयतां कालयन्तु कालय कालयतात् कालयतं कालयत कालयानि कालयाव कालयाम। आत्मनेपदपक्षे कालयतां कालयेतां कालयन्तां कालयस्व कालयेथां कालयध्वं यै कालयावहै कालयामहै। लङि परस्मैपदपक्षे अकालयत् अकालयताम् अकालयन् अकालयः अकालयतम् अकालयत अकालयन् अकालयाव अकालयाम। आत्मनेपदपक्षे
अकालयत अकालयेताम् अकालयन्त अकालयथाः अकालयेथाम् अकालयध्वम् अकालये अकालयावहि अकालयामहि। विधिनिः परस्मैपदपक्षे कालयेत् कालयेतां कालयेयुः कालयेः कालयेतं कालयेत कालयेयं कालयेव कालयेम। आत्मनेपदपक्षे कालयेत कालयेयातां कालयेरन् कालयेथाः कालयेयाथां कालयेध्वम् कालयेय कालयेवहि कालयेमहि। आशीलिङ्गि परस्मैपदपक्षे काल्यात् काल्यास्तां काल्यासुः काल्याः काल्यास्तं काल्यास्त काल्यासं काल्यास्व काल्यास्म। आत्मनेपदपक्षे कालयिषीष्ट कालयिषीयास्तां कालयिषीरन् कालयिषीष्ठाः कालयिषीयास्तां कालयिषीढ्वम् कालयिषीय कालयिषीवहि कालयिषीमहि। लुङि परस्मैपदपक्षे अचीकलत् अचीकलताम् अचीकलन् अचीकलः अचीकलतम् अचीकलत अचीकलम् अचीकलाव अचीकलाम। आत्मनेपदपक्षे अचीकलत अचीकलेताम् अचीकलन्त अचीकलथाः अचीकलेथाम् अचीकलध्वम् अचीकले अचीकलावहि अचीकलामहि। लृङि परस्मैपदपक्षे अकालयिष्यत् अकालयिष्यताम् अकालयिष्यन् अकालयिष्यः अकालयिष्यतम् अकालयिष्यत अकालयिष्यम् अकालयिष्याव अकालयिष्याम। आत्मनेपदपक्षे अकालयिष्यत अकालयिष्येताम् अकालयिष्यन्त अकालयिष्यथाः अकालयिष्येथाम् अकालयिष्यध्वम् अकालयिष्ये अकालयिष्यावहि अकालयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे क्षेपार्थे एव विल इत्यपि धातुः वर्तते, वकारादिः दन्त्योष्ठ्यादिः इति भावः। आम्, तस्य परस्मैपदपक्षे लटि वेलयति वेलयतः वेलयन्ति वेलयसि वेलयथः वेलयथ वेलयामि वेलयावः वेलयामः। आत्मनेपदपक्षे वेलयते वेलयेते वेलयन्ते वेलयसे वेलयथे वेलयेथे वेलयध्वे वेलये वेलयावहे वेलयामहे। लिटि परस्मैपदपक्षे वेलयाञ्चकार वेलयाञ्चक्रतुः वेलयाञ्चक्रुः वेलयाञ्चकर्थ वेलयाञ्चक्रतुः वेलयाञ्चक्र वेलयाञ्चकार वेलयाञ्चकर वेलयाञ्चक्रुः वेलयाञ्चक्रुम। भुवः अनुप्रयोगे वेलयां बभूव वेलयां बभूवतुः वेलयां बभूवुः वेलयां बभूविथ वेलयां बभूवथुः वेलयां बभूव वेलयां बभूव वेलयां बभूविव वेलयां बभूविम। असः अनुप्रयोगे वेलयामास वेलयामासतुः वेलयामासुः वेलयामासिथ वेलयामासथुः वेलयामास वेलयामासिव वेलयामासिव मासिव वेलयामासिम। लुटि नैव लिटि एव आत्मनेपदपक्षे वेलयाञ्चक्रे वेलयाञ्चक्राते वेलयाञ्चक्रिरे वेलयाञ्चक्रुषे वेलयाञ्चक्राथे वेलयाञ्चक्रुड्ढे वेलयाञ्चक्रे वेलयाञ्चक्रुवहे वेलयाञ्चक्रुमहे। आत्मनेपदपक्षे लुटि नैव परस्मैपदपक्षे लुटि वेलयिता वेलयितारौ वेलयितारः वेलयितासि वेलयितास्थः वेलयितास्थ वेलयितास्मि वेलयितास्वः वेलयितास्मः। ततः आत्मनेपदपक्षे वेलयिता वेलयितारौ वेलयितारः वेलयितासे वेलयितासाथे वेलयिताध्वे वेलयिताहे वेलयितास्वहे वेलयितास्महे। लृटि परस्मैपदपक्षे वेलयिष्यति वेलयिष्यतः वेलयिष्यन्ति वेलयिष्यसि वेलयिष्यथः वेलयिष्यथः वेलयिष्यामि वेलयिष्यावः वेलयिष्यामः। आत्मनेपदपक्षे वेलयिष्यते वेलयिष्येते वेलयिष्यन्ते वेलयिष्यसे वेलयिष्येथे वेलयिष्यध्वे वेलयिष्ये वेलयिष्यावहे वेलयिष्यामहे। लोटि परस्मैपदपक्षे वेलयतु वेलयतात् वेलयतां वेलयन्तु वेलय वेलयतात् वेलयतं वेलयत वेलयानि वेलयाव वेलयाम। आत्मनेपदपक्षे वेलयतां वेलयेतां वेलयन्तां वेलयस्व वेलयेथां वेलयध्वं वेलयै वेलयावहै वेलयामहै। लङि परस्मैपदपक्षे अवेलयत् अवेलयताम् अवेलयन् अवेलयः अवेलयतम् अवेलयत अवेलयम् अवेलयाव अवेलयाम। आत्मनेपदपक्षे अवेलयत अवेलयेताम् अवेलयन्त अवेलयथाः अवेलयेथाम् अवेलयध्वम् अवेलये अवेलयावहि अवेलयामहि। विधिलिङि परस्मैपदपक्षे वेलयेत् वेलयेतां वेलयेयुः वेलयेः वेलयेतं वेलयेत वेलयेयं वेलयेव वेलयेम। आत्मनेपदपक्षे
वेलयेत वेलयेयातां वेलयेरन् वेलयेथाः वेलयेयाथां वेलयेध्वं वेलयेय वेलयेवहि वेलयेमहि। आशीर्लिङ्गि परस्मैपदपक्षे वेल्यात् वेल्यास्तां वेल्यासुः वेल्याः वेल्यास्तं वेल्यास्त वेल्यासं वेल्यास्व वेल्यास्म। आत्मनेपदपक्षे वेलयिषीष्ट वेलयिषीयास्तां वेलयिषीरन् वेलयिषीष्ठाः वेलयिषीयास्थां वेलयिषीढ्वं वेलयिषीय वेलयिषीवहि वेलयिषीमहि। लुङि परस्मैपदपक्षे अवीविलत् अवीविलताम् अवीविलन् अवीविलः अवीविलतम् अवीविलत अवीविलम् अवीविलाव अवीविलाम। आत्मनेपदपक्षे अवीविलत अवीविलेताम् अवीविलन्त अवीविलथाः अवीविलेथाम् अवीविलध्वम् अवीविले अवीविलावहि अवीविलामहि। लृङि परस्मैपदपक्षे अवेलयिष्यत् अवेलयिष्यताम् अवेलयिष्यन् अवेलयिष्यः अवेलयिष्यतम् अवेलयिष्यत अवेलयिष्यम् अवेलयिष्याव अवेलयिष्याम। आत्मनेपदपक्षे अवेलयिष्यत अवेलयिष्येताम् अवेलयिष्यन्त अवेलयिष्यथाः अवेलयिष्येथाम् अवेलयिष्यध्वम् अवेलयिष्ये अवेलयिष्यावहि अवेलयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे बिलभेदने इति अस्ति धातुः। अस्य धातोः रूपाणि अधुना वदामः। तत्र आम् लटि परस्मैपदपक्षे बेलयति बेलयतः बेलयन्ति बेलयसि बेलयथः बेलयथ बेलयामि बेलयावः बेलयामः। आत्मनेपदपक्षे बेलयते बेलयेते बेलयन्ते बेलयसे बेलयेथे बेलयध्वे बेलये बेलयावहे बेलयामहे। लिटि परस्मैपदपक्षे बेलयाञ्चकार बेलयाञ्चक्रतुः बेलयाञ्चक्रुः बेलयाञ्चकर्थ बेलयाञ्चक्रथुः बेलयाञ्चक्र बेलयाञ्चकार बेलयाञ्चकर बेलयाञ्चक्रुव बेलयाञ्चक्रुम। भुवः अनुप्रयोगे बेलयां बभूव बेलयां बभूवतुः बेलयां बभूवुः बेलयां बभूविथ बेलयां बभूविथ बभूवथुः बेलयां बभूव उत्तमपुरुषे बेलयां बभूव बेलयां बभूविव बेलयां बभूविम। असः अनुप्रयोगे बेलयामास बेलयामासतुः बेलयामासुः बेलयामासिथ बेलयामासथुः बेलयामास बेलयामास बेलयामासिव बेलयामासिम। लुटि परस्मैपदपक्षे बेलयिता बेलयितारो बेलयितारः बेलयितासि बेलयितास्थः बेलयितास्थ बेलयितास्मि बेलयितास्वः बेलयितास्मः। आत्मनेपदपक्षे बेलयिता बेलयितारौ बेलयितारः बेलयितासे बेलयितासाथे बेलयिताध्वे बेलयिताहे बेलयितास्वहे बेलयितास्महे। लृटि परस्मैपदपक्षे बेलयिष्यति बेलयिष्यतः बेलयिष्यन्ति बेलयिष्यसि बेलयिष्यथः बेलयिष्यथ बेलयिष्यामि बेलयिष्यावः बेलयिष्यामः। आत्मनेपदपक्षे बेलयिष्यते बेलयिष्येते बेलयिष्यन्ते बेलयिष्यसे बेलयिष्येथे बेलयिष्यध्वे बेलयिष्ये बेलयिष्यावहे बेलयिष्यामहे। लोटि परस्मैपदपक्षे बेलयतु बेलयतात् बेलयतां बेलयन्तु बेलय बेलयतात् बेलयतं बेलयत बेलयानि बेलयाव बेलयाम। आत्मनेपदपक्षे बेलयतां बेलयेतां बेलयन्तां बेलयस्व बेलयेथां बेलयध्वं बेलयै बेलयावहै बेलयामहि बेलयामहै। लङि परस्मैपदपक्षे अबेलयत् अबेलयताम् अबेलयन् अबेलयः अबेलयतम् अबेलयत अबेलयम् अबेलयाव अबेलयाम। आत्मनेपदपक्षे अबेलयत अबेलयेताम् अबेलयन्त अबेलयथाः अबेलयेथाम् अबेलयध्वम् अबेलये अबेलयावहि अबेलयामहि। विधिलिङि परस्मैपदपक्षे बेलयेत् बेलयेतां बेलयेयुः बेलयेः बेलयेतं बेलयेत बेलयेयं बेलयेव बेलयेम। आत्मनेपदपक्षे बेलयेत बेलयेयातां बेलयेरन् बेलयेथाः बेलयेयाथां बेलयेध्वं बेलयेय बेलयेवहि बेलयेमहि। आशीर्लिङि परस्मैपदपक्षे बेल्यात् बेल्यास्तां बेल्यासुः बेल्याः बेल्यास्तं बेल्यास्त बेल्यासं बेल्यास्व बेल्यास्म। आत्मनेपदपक्षे बेलयिषीष्ट बेलयिषीयास्तां बेलयिषीरन् बेलयिषीष्ठाः बेलयिषीयास्थां बेलयिषीढ्वं बेलयिषीय बेलयिषीवहि बेलयिषीमहि। लुङि परस्मैपदपक्षे अबीबिलत् अबीबिलताम् अबीबिलन् अबीबिलः अबीबिलतम् अबीबिलत अबीबिलम् अबीबिलाव अबीबिलाम। आत्मनेपदपक्षे अबीबिलत अबीबिलेताम् अबीबिलन्त अबीबिलथाः अबीबिलेथाम् अबीबिलध्वम् अबीबिले अबीबिलावहि अबीबिलामहि। लृङि परस्मैपदपक्षे
अबेलयिष्यत् अबेलयिष्यताम् अबेलयिष्यन् अबेलयिष्यः अबेलयिष्यतम् अबेलयिष्यत अबेलयिष्यम् अबेलयिष्याव अबेलयिष्याम आत्मनेपदपक्षे अबेलयिष्यत अबेलयिष्येताम् अबेलयिष्यन्त अबेलयिष्यथाः अबेलयिष्येथाम् अबेलयिष्यध्वम् अबेलयिष्ये अबेलयिष्यावहि अबेलयिष्यामहि इति इमानि रूपाणि अत्र अस्य धातोः भवन्ति। अग्रिमधातुमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः। तावता अद्यतनपाठस्य अत्रैव उपसंहरणं कुर्मः। श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहृदिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 11 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।